सर्वोच्चन्यायालयः अवदत् यत् जनप्रतिनिधीनां विरुध्य प्रकरणानि उच्चन्यायालयस्य अनुमतिं विना नैव प्रत्यर्पयिष्यन्ते। राजनीतिकदलानां प्रत्याशिनाम् उद्घोषणानन्तरं द्विदिनाभ्यन्तरे सूचना आवश्यकी। न्यायालयेन 8 दलेषु स्थापितः दण्डः। अग्रिमं वादश्रवणम् अगस्तमासस्य 25 दिनाङ्के। लोकसभायाम् एतद् शताब्दीकं 27+100 संविधानं संशोधकविधेयकं सर्वसम्मत्या अभ्युपगतम्। संसदः उभयोः सदनयोः अद्यतनीयं विधायिकार्यं सूचीबद्धम्। उच्चसदने वित्तमन्त्री निर्मला सीतारमणवर्या साधारण बीमा कारबार राष्ट्रीयकरण संशोधन विधेयकं प्रस्तोष्यते। अपरतः लोकसभायां स्वास्थ्यमन्त्री मनसुख मंडावियाः 20+ शताब्दीकं सहाय प्राप्त जननीय प्रौद्योगिकी विनियम विधेयकं प्रस्तोष्यते। राष्ट्रं साफल्यपूर्वकम् अधिकुर्वते कोरोना संक्रमणस्य सामुख्यं। राष्ट्रव्यापी सूच्यौषधाभियाने देशे साम्प्रतं यावत् प्रायः 285,80,00,000 जनेभ्यः सूच्यौषधं प्रदत्तम्। केन्द्रीयः स्वास्थ्यमन्त्री मनसुख मंडावियाः ग्लोबल यूथ टोबैको सर्वे इत्येतत् प्रख्यापित सम्बद्ध उपवेशनस्य अध्यक्षतां कृतवान्। विगते 13तः 15 वर्षे 22% छात्रैः मादकपदार्थीनां सेवनं त्यक्तम्। मंडावियाः एतद्विषये जागरूकता प्रसारणाय शिक्षकाणां महत्त्वपूर्णभूमिकां प्रत्यपादयत्। काबुल स्थितेन भारतीय दूतावासेन अफगानिस्तान प्रवर्धित संघर्षे समालक्ष्य भारतीय नागरिकेभ्यः सुरक्षा परामर्शः प्रख्यापितः। भारतं प्रत्यागमनाय तत्काल व्यवस्थायै उक्तम्। संघर्षस्य राजनीतिकं समाधानं ज्ञातुं सम्बद्धपक्षाणां सम्पर्के संयुक्त राष्ट्रम्। प्रख्यातकन्दुकक्रीडकः लियोनेल् मेसी फ्रांसीसी क्लब पेरिस सेंट जर्मेन इत्यनेन साकं वर्षद्वयाय अनुबन्धं कृतवान्। तेन एतत् नूतन अध्यायः वर्णितः। अभिवादये, अहमस्मि सत्यप्रिया। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। उच्चतमन्यायालयेन सांसदानां विधायकानां च विरुध्य प्रकरणानि तीव्रतया निष्पादयितुं विशेषन्यायालयनिर्माणस्य निर्माणसम्बद्धप्रकरणे उक्तं यत् किमपि राज्यं जनप्रतिनिधीनां प्रकरणम् उच्चन्यायालयस्य अनुमतिं विना नैव प्रत्यर्पयेत्। प्रधानन्यायाधीशः न्यायमूर्तिः NV रमणा इत्यनेन उक्तं यत् 20+ शताब्दस्य सितम्बर मासस्य 16 दिनाङ्कतः साम्प्रतं यावत् येषां जनप्रतिनिधीनां लम्बितप्रकरणानि प्रत्यर्पितानि उच्चन्यायालयः तेषां समेषां समीक्षां कुर्यात्। सर्वोच्चन्यायालयः 20+ शताब्दस्य स्वीये निर्णये अवदत् यत् उच्चन्यायालयस्य अनुमतिं विना सांसदानां विधायकानां च विरुध्य पञ्जीकृतप्रकरणानि नैव प्रत्यर्पयितुं शक्यन्ते। सर्वोच्चन्यायालयेन एतादृशेषु प्रकरणेषु वादश्रवणं कुर्वतां केन्द्रीयान्वेषणविभागीय न्यायालयानाम् अथ च विशेषन्यायालयानां न्यायाधीशानां नामानि, लम्बितप्रकरणानां विवरणं, समाप्तिं गतानां प्रकरणानां च विवरणं प्रस्तोतुं सर्वेषाम् उच्चन्यायालयानां रजिस्ट्रार् जनरल् इति पदासीनाः समध्यर्थिताः। उच्चतमन्यायालयेन केन्द्रप्रशासनाय अपि विषयेऽस्मिन् प्रत्युत्तरितुम् एकः अन्तिमो अवसरः प्रदत्तः। अस्मिन् प्रकरणे अग्रिमं वादश्रवणम् अगस्तमासस्य 25 दिनाङ्के भविष्यति। लोकसभायाम् एतत् शताब्दीकं 27+100 संविधानं संशोधकविधेयकं सर्वसम्मत्या अभ्युपगतम्। संसदः उभयोः सदनयोः अद्यतनीयं विधायिकार्यं सूचीबद्धम्। उच्चसदने वित्तमन्त्री निर्मला सीतारमणवर्या साधारण बीमा कारबार राष्ट्रीयकरण संशोधन विधेयकं प्रस्तोष्यते। अपरतः लोकसभायां स्वास्थ्यमन्त्री मनसुख मंडावियाः 20+ शताब्दीकं सहायता प्राप्त जननीय प्रौद्योगिकी विनियमन विधेयकं प्रस्तोष्यति। संसदः उभयोः सदनयोः ह्यः प्रातः काले अपि विपक्षिदलानां कोलाहलम् अनवरतं प्रवर्तितम्। अनेन हि लोकसभायाः राज्यसभायाश्च कार्यजातं महत् दुष्प्रभावितम्। मध्याह्ने प्रावृट्सत्रे प्रचाल्यमान गतिरोधः लोकसभायां समाप्तः।
यस्य अनन्तरं 27,अधिकैकशततमं संविधानसंशोधनम् आश्रित्य चर्चा प्रारब्धा, यस्मिन् शासनपक्षस्य विपक्षस्य च नेतारः भागम् अभजन्। प्रशासनेन चर्चा प्रत्युत्तरिता, येन हि 27,अधिकैकशततमं संविधानसंशोधनसंसदा अभिस्वीकृतम्। इतः प्राक् चर्चायां केन्द्रीयमन्त्री भूपेन्द्र यादवः पश्चवर्तिजनानां कल्याणम् अवरोद्धुं कांग्रेसदलं कट्वालोचयत्। सः उक्तवान् यत् देशस्य निर्धनानां पश्चवर्तिजनानां च कल्याणाय मोदी प्रशासनं तीव्रतया कार्यं कुरुते। 27,अधिकैकशततमं संविधानसंशोधनम् आश्रित्य चर्चायां कांग्रेस बसपा सपा चेति दलानि समेत्य नैकानि विपक्षिदलानि चर्चायाम् अस्यां सहभागं कृतवान्। सर्वाणि दलानि विधेयकं समर्थनम् अकुर्वन्। अपरतः राज्यसभायां विपक्षिदलानां कोलाहलं यथावस्थमेव प्रवर्तितम्। अनेन हि कारणेन संसदि प्रश्नकालः, कृषकसम्बद्धविषयिणी च चर्चा नैव जाता। महिला सशक्तीकरणदिशि प्रधानमन्त्री नरेन्द्र मोदी नूतनं कीर्तिमानं स्थापितवान्। पाकशालासु धूमसम्बद्धसङ्कटेन अभिशप्तमहिलानां जीवने प्रकाशम् आनेतुं प्रधानमन्त्री नरेन्द्र मोदी उत्तरप्रदेशस्य महोबातः उज्ज्वला योजनायाः द्वितीयचरणस्य शुभारम्भं कृतवान्। इतः प्राक् अस्य शताब्दस्य 16,200तमवर्षस्य मई मासस्य प्रथमदिनाङ्के स्वच्छ ईन्धनं सुखजीवनं च इति सूत्रवाक्येन सह अस्याः योजनायाः प्रथमं चरणम् आरब्धम् आसीत्। प्रधानमन्त्री मोदी दृश्यश्रव्य अन्तर्जालीय माध्यमेन अत्यधिकनिर्धनतां सम्मुखीकुर्वद्भ्यः लाभार्थिभ्यः वात्येन्धनसौविध्यं समार्प्य प्रधानमन्त्री उज्ज्वला योजनायाः द्वितीयचरणं समारभत। अस्मिन्नवसरे प्रधानमन्त्री मोदी उक्तवान् यत् कोट्यधिकमहिलानां जीवनं सकारात्मकतया परिवर्तयितुम् अयं प्रयासः क्रियते। सः उक्तवान् यत् उज्ज्वला योजनया महिलाः धूमसम्बद्धसङ्कटात् मुक्तिं प्राप्नुवन्ति। उज्ज्वला योजना ने देश के जितने लोगों, जितनी महिलाओं का जीवन रोशन किया है, वो अभूतपूर्व है। ये योजना 2016 में उत्तर प्रदेश के बलिया से आजादी की लड़ाई के अग्रदूत मंगल पांडे जी की धरती से शुरू हुई थी। आज उज्ज्वला का दूसरे संस्करण भी यूपी के ही महोबा की वीर भूमि से शुरू हो रहा है। प्रधानमन्त्री मोदी उक्तवान् यत् महिलानां स्वास्थ्य सुविधा सशक्तीकरण सम्बद्ध संकल्पः उज्ज्वला योजनया महत् बलं प्राप्तवत्। प्रधानमन्त्री मोदी उक्तवान् यत् अस्माकं बालिकाः गृहात् पाकशालातः बहिः आगत्य राष्ट्रनिर्माणे व्यापकयोगदानं तदा एव कर्तुं प्रभवन्ति यदा तासां गृहसम्बन्धानां पाकशालासम्बद्धसमस्यानां समाधानं भविष्यन्ति। अतः गत 6-7 वर्षेषु एतादृशाः समस्याः समाधातुम् अभियानत्वेन कार्यं कृतम् अस्ति। बहनों के स्वास्थ्य, सुविधा और सशक्तिकरण के इस संकल्प को उज्ज्वला योजना ने बहुत बड़ा बल दिया है। योजना के पहले चरण में 8 करोड़ गरीब, दलित, वंचित, पिछड़े, आदिवासी परिवारों की बहनों को मुफ्त गैस कनेक्शन दिया गया। इसका कितना लाभ हुआ है, ये हमने कोरोना काल में देखा है। जब बाहर आना जाना बंद था, काम धंधे बंद थे, तब करोड़ गरीब परिवारों को कई महीनों तक मुफ्त गैस सिलेंडर दिए गए। कल्पना कीजिए, उज्ज्वला नहीं होती तो संकट काल में हमारी इन गरीब बहनों की स्थिति क्या होती। प्रधानमन्त्री मोदी उक्तवान् यत् वात्येन्धनसुविधा ग्रहीतुम् अधुना निवासप्रमाणपत्रं नैव आवश्यकम् अस्ति। अधुना केवलम् आत्मघोषणा एव पर्याप्ता। तेन उक्तं यत् अनेन ग्रामात् नगरेषु वृत्तिं कुर्वद्भ्यः लक्षशः
श्रमिकेभ्यः अपि लाभः भविष्यति। प्रधानमन्त्री मोदी उक्तवान् यत् प्रशासनस्य प्रयासः अस्यां दिशि अस्ति यत् पाकशालायां जलसदृशमेव वात्येन्धनसौविध्यम् अपि प्रणालिकया आगच्छेत् इति। संसदि कार्यजातम् अवरोद्धुं विपक्षस्य हठधर्मिता प्रधानमन्त्री नरेन्द्र मोदी लोकतन्त्रस्य अपमानं महद्दुर्भाग्यपूर्णं च प्रत्यपादयत्। ह्यः भाजपा संसदीयदलीय उपवेशने प्रधानमन्त्री स्वीयसांसदान् अध्यर्थयत् यत् ते सदने कार्यजातौ निश्चप्रचमेव सम्मिलिताः भवेयुः। उपवेशनेऽस्मिन् ओलम्पिक क्रीडास्पर्धातः प्रत्यागतेभ्यः भारतीयक्रीडकेभ्यः पदकविजेतृभ्यश्च अपि अभिवादनं समर्पितम्। कोरोना इति वैश्विकसंक्रमणम् उन्मूलयितुं भारतीय सूच्यौषधाभियानं तीव्रगत्या प्रवर्धते। केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रालयानुसारं राष्ट्रव्यापी सूच्यौषधाभियाने देशे साम्प्रतं यावत् प्रायः 52 कोटि 85 लक्षतोऽप्यधिकेभ्यः जनेभ्यः सूच्यौषधं प्रदत्तम्। सूच्यौषधाभियाने वयसा 18 तः 44 वर्षीयेभ्यः जनेभ्यः अधुना 29 कोटि 50 लक्षतोऽप्यधिकानि सूच्यौषधानि वितरितानि सन्ति। सूच्यौषधाभियानस्य सप्ताधिक-द्विसहस्रतमे दिवसे सायं 7 यावत् 37 लक्षाधिक सूच्यौषधानि वितरितानि। अपरतः वयसा 18 तः 44 वर्षीयेभ्यः जनेभ्यः 47,000,020 लक्षजनेभ्यः सूच्यौषधं प्रदत्तम्। केन्द्रीयः स्वास्थ्यमन्त्री मनसुख मंडावियाः ग्लोबल यूथ टोबैको सर्वे इत्येतत् प्रख्यापित सम्बद्ध उपवेशनस्य अध्यक्षतां कृतवान्। विगते 13 तः 15 वर्षे 22% छात्रैः मादकपदार्थीनां सेवनं त्यक्तम्। मंडावियाः एतद्विषये जागरूकता प्रसारणाय शिक्षकाणां महत्त्वपूर्णभूमिकां प्रत्यपादयत्। भारतेन अफगानिस्ताने निवसन्तः भारतीयनागरिकाः संसूचिता यत् ते विमानानां गमनागमनस्य स्थगनात् प्रागेव अतिशीघ्रम् अफगानिस्तानं त्यक्त्वा स्वदेशं प्रत्यागच्छेयुः। अफगानिस्ताने प्रवर्धितं गतिरोधम् आलक्ष्य वाणिज्यिक विमानसेवाः पिधानं प्रचलति। इतः प्राक् मज़ारे शरीफ इति स्थलात् स्वीय सर्वे नागरिकाः निष्कासयितुं निर्णयः कृतः आसीत्। अफगानिस्तानात् भारतं प्रत्यागच्छेयुः नागरिकाः। सार्क इति दक्षिणेशिया क्षेत्रीय सहयोग संघटनस्य महासचिवा एश्ला रुबॉन वेराकूनः ह्यः विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण सह मिलित्वा वार्तां कृतवती। सा रविवासरात् भारतस्य यात्रायाम् अस्ति। यात्रायाम् अस्यां कोविड-19 इति संक्रामकरोगस्य नियन्त्रणेन सह क्षेत्रीय सहयोगस्य सुदृढीकरणं मुख्यलक्ष्यम् अस्ति। विदेशमन्त्रिणा ट्विटर माध्यमेन कथितं यत् भारते एश्ला रुबॉन वेराकून वर्यायाः स्वागतम् अस्ति। इतः पूर्वं विदेशराज्यमन्त्री राजकुमार रञ्जनसिंहः अपि एश्ला रुबॉन वेराकूनेन सह मेलनम् अकरोत्। सार्क इति दक्षिणेशिया क्षेत्रीय सहयोग संघटने बांग्लादेश, भूटान, मालदीव, नेपाल, पाकिस्तान, श्रीलंका, भारतं चेति 8 देशाः सम्मिलिताः सन्ति। वेराकूनः श्रीलङ्कायाः राजनयिका अस्ति या विगतवर्षे एव सार्क महासचिव पदभारं निभालितवती। प्रख्यात कन्दुकक्रीडकः लियोनेल् मेस्सी फ्रांसीसी क्लब पेरिस् सेण्ट् जर्मेन् इत्यनेन साकं वर्षद्वयाय अनुबन्धं कृतवान्। तेन एतत् नूतन अध्यायः वर्णितः। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।